వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాలాయాः कृते सर्वेभ्यः स्वागतं व्याहरामि. अहं श्रीपादसत्यनारायणमूर्तिः. अद्य नवाह्निकमहाभाष्ये अष्टमाह्निके अचः परस्मिन् पूर्वविधौ इति सूत्रे विधिग्रहणस्य प्रयोजनम् अपरविधाविति वक्तव्यम् इति तथा योगस्यास्य प्रयोजनानि एतान् अंशान् पाठयामि. अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति. प्रथमः अंशः विधिग्रहणं पूर्वस्मात् विधिः पूर्वविधिः पूर्वस्य विधिः पूर्वविधिः इति उभयविध समास संपादनाय क्रियते. तत्र पूर्वस्मात् विधिः नाम पूर्वस्मात् परस्य विधिः. तस्य किं प्रयोजनम् इत्युक्तौ प्रथमं प्रयोजनम् उच्यते बेभिदिता चेच्छिदिता. बेभिद्य यङन्तात् तृच् प्रत्ययः. तत्र बेभिद्य यस्य हलः इति यलोपः अल्लोपः. बेभिदिता पूर्वस्मात् परस्य विधौ कर्तव्ये स्थानिवत्वेन किं सिद्ध्यति? बेभिदिता इत्यत्र बेभिद्य अल्लोपस्य स्थानिवत्वेन तेन व्यवधानात् एकाच उपदेशे अनुदात्तात् इति इन्निषेधः न भवति. अयं प्रथमः अंशः. द्वितीयः पूर्वस्मात् विधिः इत्यस्य द्वितीयं प्रयोजनं माथितिकः. तत्र माथितिकः ठक् प्रत्ययान्तं रूपम् एतत्. माथित् इक एवं स्थिते तान्तत्वेन इसुसुक्तान्तात् कः इति कप्रत्ययः प्राप्नोति. पूर्वस्मात् परस्य विधौ स्थानिवत्वे तान्तत्वाभावेन अल्लोपस्य स्थानिवत्वात् तान्तत्वाभावेन कादेशस्य प्राप्तिः नास्ति. तृतीयः अंशः पूर्वस्मात् परस्य विधौ कर्तव्ये अपीपचन् इति एकं प्रयोजनम्. अपीपचन् पच धातोः निजन्तात् लुङ् झिप्रत्ययः. अपीपच अन्ति झोन्तः इतश्च संयोगान्तलोपः. अपीपच अन्त् अन्. एवं स्थिते स्थानिवत्वेन झ्यत्वात् सिजभ्यस्तविधिभ्यश्च झेः जुसादेशः प्राप्नोति. पूर्वस्मात् परस्य विधौ कर्तव्ये स्थानिवत्वेन तत्र जुसादेशस्य आपत्तिः नास्ति इति. एतानि प्रयोजनानि प्रत्याख्यातानि. प्रत्याख्यातानि नाम अन्यथा सिद्धानि इति अयम् अंशः पाठ्यांशे विव्रियते. चतुर्थः अंशः विधिग्रहणस्य
प्रयोजनम् अचः परस्मिन् पूर्वः इत्येव भवतु तेनैव पूर्वस्मात् परस्य पूर्वस्य विधौ कर्तव्ये उभयविधः समासः भवति। अतः एतानि प्रयोजनानि अन्यथा सिद्धानि इत्युक्तौ प्रयोजनान्तरं तत्र दर्शितं वर्तते विधिग्रहणस्य पाठ्यांशे तदुच्यते। ततः पंचमः अंशः अपरविधाविति वक्तव्यम् इति। पूर्वविधौ इत्यस्य स्थाने अपरविधौ इति वक्तव्यं। तस्य किं प्रयोजनं? स्वविधौ स्थानिवद्भावः यथा स्यात् तस्य आयन् आसन् इत्यादीनि प्रयोजनानि दर्शितानि तेषामपि अन्यथा सिद्धत्वात् अपरविधाविति न वक्तव्यम् इति तत्र सिद्धान्तितम्। अन्तिमः अंशः अस्य योगस्य कानि प्रयोजनानि? अस्य योगस्य पंच प्रयोजनानि दर्शितानि। स्तोष्याम्यहं पादिकम् औदवाहिम् इत्यादि रीत्या अचः परस्मिन् इति स्थानिवद्भावस्य पंच प्रयोजनानि प्रदर्शितानि। एतानि अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः अचः परस्मिन् पूर्वविधौ इति सूत्रं कुतः आरब्धं? स्थानिवदादेशो नल्विधौ इति सूत्रम् अस्ति किल इत्युक्तौ अलाश्रये विधौ स्थानिवत् सूत्रं न प्रवर्तते। अतः अल्विध्यर्थम् इदं सूत्रम् आवश्यकम् इत्युक्तम्। भवतु पूर्वविधौ इत्यत्र विधिग्रहणं मास्तु। अचः परस्मिन् पूर्वः तदेव भवतु। तेनैव षष्ठ्यर्धे पूर्वः इति प्रथमा, एवञ्च पूर्वस्य पूर्वसम्बन्धि कार्यमेव भवति। अतः विधिग्रहणं किमर्थम् इति प्रश्नः आगतः। तस्य समाधानं किमुक्तं? सर्वविभक्त्यन्तः समासः यथा विज्ञायेत इति। सर्वविभक्त्यन्तः पूर्वविधिः इत्यत्र द्विधा समासः वक्तुं शक्यते। पूर्वस्य विधिः पूर्वविधिः, पूर्वस्मात् विधिः पूर्वविधिः। पूर्वस्मात् विधिः नाम पूर्वस्मात् परस्य विधिः। एवञ्च पूर्वस्य विधौ कर्तव्ये स्थानिवद्भावः, पूर्वस्मात् परस्य विधौ कर्तव्ये अपि स्थानिवद्भावः इति उभयविध समास संग्रहाय विधिग्रहणं कृतम्। तत्र पूर्वस्य विधिः तस्य प्रयोजनं पूर्वमेव उक्तं। पूर्वस्य विधौ कर्तव्ये स्थानिवत्वम् इति। किम् उदाहरणं पूर्वं प्रदर्शितं? नैधेयः निधेः अपत्यम्। निधि शब्दात् यतश्चानीयः यतः द्व्यच् भवति, अतएव अपच्यार्थे ढक् प्रत्ययः। निधि येया आदिवृद्धिः नैधेय इति रूपं भवति। निधेः अपत्यं नैधेयः इति। यदि पूर्वविधिः नाम पूर्वस्य विधिः पूर्वविधिः इति न स्यात् तर्हि अत्रापि स्थानिवद्भावेन कस्य स्थानिवत्वम्? आकारलोपस्य स्थानिवत्वम्। तर्हि द्व्यस्त्वं न स्यात्।
तदानीं ढक् प्रत्ययः न भवेत्। अतः पूर्वस्य विधौ कर्तव्ये स्थानिवद्भावः। द्वितीयं प्रयोजनं किमुक्तं? पूर्वस्मात् परस्य स्थानिवद्भावः। तत्र प्रयोजनत्रयं प्रदर्शितं। बेभिदित बेभिद्य इति यङन्तात् तृच् प्रत्ययः, माथितिकः मथितं पण्यमस्य ठक् प्रत्ययः, अपीपचन् पच धातोः निजन्तात् लुङ्। एवं रीत्या पूर्वस्मात् परस्य विधौ कर्तव्ये प्रयोजनत्रयं प्रदर्शितं। बेभिदित इत्यत्र इन्निषेधः प्राप्नोति एकाच उपदेशे अनुदात्तात्। पूर्वस्मात् परस्य विधौ कर्तव्ये स्थानिवत्वेन एकाच उपदेशे अनुदात्तात् इति इन्निषेधः न भवति। माथितिकः इत्यत्र माथित् इक तान्तत्वेन इसु सुक्तान्तात् कः कः प्राप्नोति। इदानीम् अल्लोपस्य स्थानिवत्वेन तान्तत्वाभावात् कादेशस्य प्राप्तिः नास्ति। एवम् अपीपचन् सिजभ्यस्तविधिभ्यश्च इति जुस् प्राप्नोति, तस्यापि वारणं कृतम्। एतत्त्रयं निरस्तं कुतः? अन्यथा सिद्धत्वात्। तत् पाठ्यांशे विव्रियते। अपरः अंशः पूर्वविधौ इत्यस्य स्थाने अपरविधाविति वक्तव्यम् इति। किमर्थम् अपरविधाविति वक्तव्यम् इत्युक्तौ स्वविधौ स्थानिवद्भावः यथा स्यात् इति। तस्य आयन् आसन् धिन्वन्ति एतानि प्रयोजनानि प्रदर्शितानि। आयन् इनोयन्, आसन् श्नसोरल्लोपः उभयत्रापि अजादित्वाभावेन आडागमः न प्राप्नोति। अतः स्वविधौ स्थानिवद्भावः इत्युक्तम्। एवं धिन्वन्ति इत्यत्र धिन्व अन्ति, तत्र कः प्राप्नोति? धिन्व इडागमः प्राप्नोति। स्वविधौ स्थानिवद्भावे स्वविधौ स्थानिवत्वात् तत्र इडापत्तिः नास्ति, वलाद्यार्थधातुकत्वाभावात् इति स्वविधौ स्थानिवद्भावस्य आयन् आसन् धिन्वन्ति इति एतानि प्रयोजनानि प्रदर्शितानि। वस्तुतः अपरविधाविति वक्तव्यम् इति वचनम् एकदेशिनः, नाम एतद्भाष्यम् एकदेशि भाष्यम्, तत् अनन्तरं प्रत्याख्यातम्। पूर्वविधिः इति वर्तते किल, विधिग्रहणं विधीयते इति विधिः, कर्मणि किप्रत्ययः, विधानं विधिः, भावेपि किप्रत्ययः, नाम पूर्वस्य विधिं प्रति पूर्वस्य स्थितिं प्रति। पूर्वस्य विधिं प्रति इत्युक्तत्वेन आयन् आसन् इत्यादीनि प्रयोजनानि सिद्ध्यन्ति। अतः तेषां प्रयोजनानाम् अन्यथा सिद्धत्वेन स्वविधौ स्थानिवद्भावस्य अपरविधाविति वक्तव्यम् इति वचनस्य आवश्यकता नास्ति। अन्तिमः अंशः अस्य योगस्य कानि प्रयोजनानि? कस्य? अचः परस्मिन् पूर्वविधौ स्तोष्याम्यहं पादिकः
पादिकम् औदवाहिम् एवं रीत्या अस्य अचः परस्मिन् इति सूत्रस्य प्रयोजनानि दर्शितानि। पादिकः नाम पाद् शब्दस्य पादः पत् पदादेशः प्राप्नोति। स्थानिवत्वेन सः वार्यते। एवं औदवाहिः तत्रापि स्थानिवत्वेन वूट् वार्यते। एवं रीत्या अस्य योगस्य प्रयोजनानि प्रदर्शितानि। अचः परस्मिन् पूर्वविधौ अल्विद्यर्थम् इदं सूत्रं स्थानिवदादेशो नल्विधौ इति वर्तते किल। इदं सूत्रं किमर्थम् इत्युक्तौ पूर्वस्मिन् पाठ्यांशे निरूपितं वर्तते। वव्रश्च तत्र अल्विधित्वेन कस्य न संप्रसारणे संप्रसारणम् इति संप्रसारणनिषेधस्य अल्विधित्वेन अनल्विधौ इति निषेधः प्रवर्तते। अतः अल्विधावपि स्थानिवद्भाव संपादनाय किम् अपेक्ष्यते? अचः परस्मिन् पूर्वविधौ इति सूत्रम् अपेक्ष्यते, आवश्यकम् इत्युक्तम्। भवतु अचः परस्मिन् पूर्वः तावन्मात्रं भवतु, विधिग्रहणं किमर्थम् इति प्रश्नः आगतः। तस्य समाधानम् उच्यते। सर्वविभक्त्यन्तः समासः यथा विज्ञायेत इति। पूर्वविधिः तत्र पूर्वस्य विधिः पूर्वविधिः इति वक्तुं शक्यते। पूर्वस्मात् विधिः पूर्वविधिः नाम षष्ठ्यन्तस्य पञ्चम्यन्तस्य च विधिशब्देन समासः कर्तुं शक्यते। तत्र विधिशब्दस्य प्रयोजनं वर्तते उभयविध समास संग्रहः। एवञ्च पूर्वस्य विधौ कर्तव्ये स्थानिवद्भावः, एवं पूर्वस्मात् परस्य विधौ कर्तव्ये स्थानिवद्भावः। पूर्वस्य विधौ कर्तव्ये स्थानिवद्भावस्य किम् उदाहरणं वर्तते? नैधेयः। नैधेयः निपूर्वक धाधातोः उपसर्गे घोः किः इति किप्रत्ययः। आतो लोप इति च आकारलोपः। निधा इ आकारलोपे निधि शब्दः निष्पन्नः। निधेः अपत्यं निधि शब्दात् द्व्यष्ट्वेन इतश्चानीयः इति सूत्रेण ढक् प्रत्ययः। ढस्य येयादेशे आदिवृद्धौ नैधेयः। इदानीं पूर्वविधिः इति नास्ति। तदानीं स्थानिवद्भावः प्रवर्तते। परनिमित्तः अजादेशः नाम आतो लोप इति च इति आकारलोपः वर्तते किल, तस्य स्थानिवद्भावः। तस्य स्थानिवत्वेन नि धा इ नाम त्रियच् भवति। त्रियस्त्वं द्वियस्त्वस्य प्रतिबन्धकं भवति। तदानीम् इतश्चानीयः इति ढक् प्रत्ययः न भवेत्। अयं दोषः वर्तते। अतः पूर्वस्य विधौ कर्तव्ये। अत्र पूर्वस्य कार्यं किमपि नास्ति। अतः स्थानिवत्वस्य प्रसक्तिः नास्ति इति पूर्वस्य विधौ कर्तव्ये इत्यस्य प्रयोजनं वर्तते। इदानीम् अपरं प्रयोजनं कस्य? पंचमी समासस्य। पंचमी समासस्य नाम पूर्वस्मात् विधिः पूर्वविधिः, पूर्वस्मात् परस्य विधिः इति। इदानीं किम् उदाहरणं? बेभिदित चेच्छिदित इति उदाहरणद्वयं प्रदर्शितं। बेभिदित
पौनःपुण्ये अर्थे अथवा अतिशयार्थे भिद् धातोः यङ् प्रत्ययः केन सूत्रेण धातोरेकाचो हलादेः क्रियासमभिहारे यङ् प्रत्यये संयङोः द्वित्वे अभ्यासकार्ये बेभिद्य इति। सनाद्यन्ताः धातवः धातुसंज्ञा बेभिद्य कर्तरि नुवुल् तृचौ तृच् प्रत्ययः कथं वर्तते बेभिद्य तृ एवं स्थिते यस्य हलः हलः परस्य यशब्दस्य लोपः स्यात् य इति संघातस्य ग्रहणं तर्हि यशब्दस्य नाम आदेः परस्य यद्विहितं तत् तस्य आदेः बोध्यम् इति नाम केवलं यकारस्य लोपः अनन्तरम् अल्लोपः अतोलोपः अनेन सूत्रेण अल्लोपः अल्लोपे बेभिद् तृ एवं स्थिते इडागमे बेभिदितृ प्रथमा विभक्तौ एकवचने धाता इतिवत् बेभिदिता इति रूपम् अत्र बेभिद्य इत्यत्र किं कृतम् अतोलोपः इदानीम् अल्लोपस्य अत्र बेभिद् तृ एवं वर्तते किल बेभिद् तृ एवं स्थिते एकाच उपदेशेऽनुदात्तात् इति इन्निषेधः प्राप्नोति कुतः इत्युक्तौ उपदेशे यः धातुः एकाच् भिद् धातुः उपदेशे एकाच् अतः ततः परस्य वलादेः आर्धधातुकस्य इन्निषेधः प्राप्नोति इदानीम् अयं दोषः वार्यते कथं पूर्वस्मात् परस्य विधौ कर्तव्ये स्थानिवद्भावः कस्य अल्लोपस्य स्थानिवद्भावः अल्लोपस्य स्थानिवत्वे तत्र एकाचः परः वलादिः आर्धधातुकप्रत्ययः न भवति अतः एकाच उपदेशेऽनुदात्तात् इति इन्निषेधस्य अत्र प्रवृत्तिः नास्ति एवमेव चेच्छिदिता इति इदमेकं प्रयोजनं पूर्वस्मात् परस्य इति पञ्चमी समासस्य अन्यदेकं प्रयोजनं माथितिकः माथितिकः कथं प्रक्रिया मथितं पण्यम् अस्य मथितशब्दः तदस्य पण्यं तेन सूत्रेण ठक् प्रत्ययः ठस्य एकः मथित एक तद्धितेष्वजामादेः आदिवृद्धिः किति च आदिवृद्धिः माधित एक यस्येति च भस्य इवर्णावर्णयोः लोपस्यात् ईकारे तद्धिते च परे लोपे अकारलोपे माथितिकः इति रूपम् इदानीं माथित् इक एवं वर्तते माथित् तान्तः भवति तर्हि इसु सुक्तान्तात् कः कादेशः प्राप्नोति ठकः कादेशः प्राप्नोति अयं दोषः स च दोषः अनेन पञ्चमी समासेन वार्यते पूर्वस्मात् परस्य विधिः कादेशः कादेशे कर्तव्ये अल्लोपस्य स्थानिवद्भावः तेन तान्तत्वाभावेन कादेशस्य अत्र प्राप्तिः नास्ति अतः अयं दोषः वारितः पञ्चमी समासेन
पूर्वस्मात् परस्य इति पंचमी समासस्य अन्यदेकं प्रयोजनम् अपीपचन् इति। अपीपचन् कथम् अपीपचन्? पच धातोः निच् निजन्तात् लुङ् लुङि चिलिप्रत्यये चिलेः चङादेशे निश्रिदुश्रुभ्यः कर्तरि चङ चङादेशे चङि द्वित्वे अभ्यासकार्ये अपीपच आ झि अपीपचन् प्रथमपुरुष बहुवचनं झोन्तः एतश्च संयोगान्तस्य लोपः अपीपच आ अपीपच अपीपच अन् पररूपे अपीपचन् इति रूपम्। इदानीम् अपीपच अपीपच किमस्ति? झि चङ अपीपच अन् अतो गुणे पररूपं कृतं। परादिवद्भावेन तत्र प्रत्ययत्वं स्थानिवद्भावेन झित्वं। तदानीं सिजभ्यस्तविधिभ्यश्च अभ्यस्तात् परस्य झेः जुसादेशः प्राप्नोति। अयं दोषः। पूर्वस्मात् परस्य विधौ स्थानिवत्वम् इत्युक्तौ नियन्तात् किल, अतः निलोपः कृतः। निलोपस्य स्थानिवद्भावः। स्थानिवत्वे तेन व्यवधानात् अभ्यस्तात् झेः परत्वाभावेन जुसापत्तिः नास्ति इति पंचमी समासस्य एतानि प्रयोजनानि प्रदर्शितानि। तदानीं सिद्धान्ती वदति नैतानि सन्ति प्रयोजनानि इति। विधिग्रहणस्य उभयविध समासः उभयविध समास संपादनं प्रयोजनम् इत्युक्तम्। इदानीं सिद्धान्ती किं कथयति? नैतानि सन्ति प्रयोजनानि नाम विधिग्रहणस्य एतानि प्रयोजनानि इति वक्तुं न शक्यते। अर्थात् एतानि इष्टानि वा न वा, एतानि इष्यन्ते परन्तु अन्यथा सिद्धानि। अतः विधिग्रहणस्य एतानि प्रयोजनानि नाम पूर्वस्मात् परस्य विधौ पूर्वस्य विधौ एतादृश उभयविध समास संग्रहाय विधिग्रहणम् इति यदुक्तं तत्तु नोचितं। तर्हि आयन् आसन् एतेषां कथम् इत्युक्तौ तत्र अचः परस्मिन् पूर्वः इति एकः योगः, विधिः इति अपरः योगः। अथवा विधिग्रहणं मास्तु अचः परस्मिन् पूर्वः इति। पूर्वः इति प्रातिपदिकनिर्देशः। सामान्यतः उत्सर्गतः प्रथमाविभक्तौ एकवचनं। प्रातिपदिकनिर्देशाश्च अर्धतन्त्राः भवन्ति। एवञ्च या या विभक्तिः तत्र इष्यते सा सा विभक्तिः तत्र बुद्ध्यारूढा भवति। प्रकृते पूर्वस्य विधिः इत्यपि अपेक्ष्यते, पूर्वस्मात् इत्यपि अपेक्ष्यते। अतः उभयविध समासः अत्र संगृहीतः भवति। प्रातिपदिक निर्देशाश्च अर्थतन्त्राः भवन्ति इति। पूर्वः इत्यनेन पूर्वस्य विधिः सः अपि आगतः। पूर्वस्मात् विधिः
पूर्वस्मात् परस्य विधौ इत्यर्थलाभेन आयन् आसन् एतादृशं सर्वं संगृहीतं भवति इति। अत्र कथम् अयमर्थः? पूर्वं किमुक्तं? प्रयोजनानि उक्तानि। पूर्वविधौ पूर्वस्मात् परस्य पूर्वस्य इति। पूर्वस्मात् परस्य इत्यस्य प्रयोजनानि उक्तानि। तानि प्रयोजनानि प्रकारान्तरेण सिद्ध्यन्ति। अर्थात् पूर्वस्मात् विधिः पूर्वस्य विधिः इति उभयविध समासः लभ्यते इति पूर्वमुक्तं। कथं लभ्यते इत्युक्तं? प्रातिपदिकनिर्देशाः अर्धतन्त्राः भवन्ति अचः परस्मिन् पूर्वः इति। तत्र अचः परस्मिन् पूर्वः इति एकः योगः विधिः इति। उभयं किमर्थम् इति प्रश्नः। अचः परस्मिन् पूर्वः अथवा अचः परस्मिन् पूर्व। पूर्व इत्युक्तौ लुप्तषष्ठीकम्। यदि पूर्वः इत्युच्यते तर्हि षष्ठ्यर्थे प्रथमा। परनिमित्तः अजादेशः स्थानिवत् स्यात् इति। ततः किमुक्तं? विधिः इत्युक्तं। पूर्वयोगेन सिद्धे अयं नियमाय भवति। कथं नियमः? स्थानिवदेव यथा स्यात् स्वाश्रयं मा भूत् इति। स्थानिवदेव यथा स्यात् स्वाश्रयं मा भूत् इति। एतावता किमागतं? विधिग्रहणं मास्तु अचः परस्मिन् पूर्वः इति योगेनैव सर्वं सिद्ध्यते। अतः अचः परस्मिन् पूर्वः पूर्वस्य विधिः पूर्वस्मात् परस्य विधिः उभयं लभ्यते। तथा च विधिग्रहणम् अनावश्यकम् इति विधिग्रहण प्रत्याख्यातुः आशयः। विधिग्रहणं प्रत्याख्यातं। तदानीं विधिग्रहणस्य प्रयोजनम् उच्यते। अचः परस्मिन् पूर्व इति एकः योगः, विधिः इति अपरः योगः। पूर्वेण योगेन स्थानिवद्भावे सिद्धे पुनः अपरः योगः किमर्थः इति प्रश्नः आगच्छति। विधिग्रहणं किमर्थम् इत्युक्तौ नाम अपरः योगः तस्य प्रयोजनं किम् इत्युक्तौ विधिग्रहणं नियमाय भवति। स्थानिवदेव यथा स्यात् स्वाश्रयं मा भूत् इति। स्थानिवदेव यथा स्यात् स्वाश्रयं मा भूत् इति नियमाय भवति। अस्य प्रयोजनं वायुवोः वायुशब्दात् वोस् प्रत्ययः युको यणचि यणादेशः वायुवोस् वायु यकार वकार वोकार। अत्र लोपो व्योर्वलि यकारस्य वल्परत्वेन लोपः प्राप्नोति। इदानीं विधिग्रहणेन किं ज्ञापितं? स्थानिवदेव यथा स्यात् स्वाश्रयं मा भूत्। नाम स्थानिनि सति यद्भवति तदेव भवति। स्वाश्रयं मा भूत्। आदेशाश्रयं यत् कार्यं वर्तते तत्कार्यं तत्र वार्यते। वायु वोस् यणादेशे
वायुवोस् अत्र स्थानिवत्वेन उत्वम् एवञ्च वल्परत्वं नास्ति तथापि स्वाश्रयं वल्त्वं वर्तते किल इत्युक्तौ विधिग्रहणबलात् आदेशाश्रयं यद्वर्तते तत् न भवति अतः वायुवोः इत्यत्र यलोपापत्तिः नास्ति इति विधिग्रहणस्य प्रयोजनं प्रदर्शितम्। अन्यः अंशः पूर्वविधौ इत्यस्य स्थाने अपरविधाविति वक्तव्यम् इति। किमर्थम् एतदुच्यते? यदि पूर्वविधिः नाम पूर्वस्य विधिः नाम पूर्वस्य कार्यं यदि पंचमी समासः तर्हि पूर्वस्मात् परस्य विधिः नाम पूर्वस्य कार्यम् अथवा परस्य कार्यं यदा स्वस्य कार्यं क्रियते तदानीं स्थानिवद्भावः न प्रवर्तते। स्वविधावपि स्थानिवद्भावसम्पादनाय किमुच्यते? केनचित् एकदेशिना अपरविधाविति वक्तव्यम् इति। अपरविधौ न परविधिः नाम पूर्वविधिः भवति स्वविधिरपि भवति। एवञ्च स्वविधौ स्थानिवद्भावः अपेक्ष्यते इति। तस्य प्रयोजनानि उच्यन्ते। प्रथमतः प्रथमं प्रयोजनम् आयन् आसन्। आयन् कः धातुः? इण् धातोः लङ् प्रथमपुरुष बहुवचनम्। इण् झि इण् अन्ति शप् शपः लुक् इ अन् एवं स्थिते इनोयन् इकारस्य यकारादेशः य अन् एवं स्थिते अजादित्वं नास्ति तर्हि आडागमः न भवेत्। एवं आसन् आसीत् आस्ताम् आसन् आसन् अत्रापि श्नशोरल्लोपः। अत्र किं न प्राप्नोति? अजादित्वाभावेन आडागमः न प्राप्नोति। पूर्वस्य विधिः नास्ति पूर्वस्मात् परस्य विधिः नास्ति अतः अत्र अचः परस्मिन् इति स्थानिवद्भावः न प्रवर्तते। स्वविधौ स्थानिवद्भावः तर्हि स्वस्य विधिः तदानीं स्थानिवत्वेन यकारस्य स्थानिवत्वेन अस्त्वात् अजादित्वेन आडागमः सिद्ध्यति। आयन् आसन् इति। द्वितीयं प्रयोजनं कस्य? स्वविधौ स्थानिवद्भावस्य। ध्यन्वन्ति कृण्वन्ति धिविप्रीणने इदितो नुम् धातोः नुमागमः धिन्व धिन्व झि अन्ति धिन्वि कृण्व्योः अच इति सूत्रम्। अनेन सूत्रेण वुप्रत्ययः अकारः अन्तादेशः नाम वकारस्य अकारः अन्तादेशः। तर्हि प्रक्रिया कथं वर्तते? धेना वु अन्ति धेना वु अतो लोपः धेनु अन्ति यनादेशे ध्यन्वन्ति। इदानीं ध्यन्वन्ति अत्र किं प्राप्नोति? आर्धधातुकस्येड्वलादेः धिन्व उकारस्य स्थाने वकारः।
उकारवृत्ति आर्धधातुकत्वम् अस्यापि अस्ति तर्हि इडागमः प्राप्नोति। स्वविधौ स्थानिवत्वस्वीकारे स्थानिवद्भावेन वलाद्यार्धधातुकत्वं नास्ति, अतः इडागमः वार्यते। तृतीयं प्रयोजनं स्वविधौ स्थानिवद्भावस्य दध्यत्र मध्वत्र दधि अत्र इको यणचि यणादेशः। यणादेशे दध य अत्र एवं स्थिते दध य अत्र दध्यत्र अत्र दध य एवमस्ति किल, एवं स्थिते दधि पदं भवति, दधय पदं भवति। तर्हि संयोगान्तं यत् पदं तदन्तस्य लोपः यकारस्य लोपः प्राप्नोति। एवं मध्वत्र स्वविधौ स्थानिवद्भावस्वीकारे तत्र दधि दधय स्थानिवद्भावेन संयोगस्य अभावेन संयोगान्तस्य लोपः इत्यस्य प्रसक्तिः नास्ति। अन्यत् प्रयोजनं स्वविधौ स्थानिवद्भावस्य चक्रतुः क्रीधातोः चकार चक्रतुः चक्रुः चक्रतुः अतुस् लिट् तस् तसः अतुस् आदेशः। कृ कृ अतुस् क्रीधातुः किल, कृ अतुस् यणादेशः कृतः। कृ ककार रेफ उभयम्। इदानीम् एकाचो द्वे प्रथमस्य लिट् धातोरणभ्यासस्य इति द्वित्वं कर्तव्यम्। एकाचो द्वे अजादेर्द्वितीयस्य एकास् यद्भवति तदानीमेव द्वित्वम्। इदानीं कृ इति साचकं न भवति, निरचकत्वेन अत्र द्वित्वं न प्रवर्तते। स्वविधौ स्थानिवद्भावे साचकं भवति, अतः द्वित्वं प्रवर्तते इति स्वविधौ स्थानिवद्भावस्य आयन् आसन् धिन्वन्ति कृण्वन्ति दध्यत्र मध्वत्र चक्रतुः इति प्रयोजनानि प्रदर्शितानि। इदानीं स्वविधौ यदि स्थानिवत्वम् अङ्गीक्रियेत तर्हि अनिष्ट प्रसज्यते। कुत्र कुत्र द्वाभ्याम् एकम् उदाहरणं स्वीकुर्मः। द्विशब्दः भ्यां प्रत्ययः द्विभ्यां च्यदादीनामः अत्वं द्वभ्यां सुपि च ययादौ सुपि परे अजन्तस्य अङ्गस्य दीर्घः। इदानीं च्यदादीनामः इति सूत्रेण इकारस्य अकारः कृतः। यदि स्वविधौ स्थानिवद्भावः तर्हि अदन्तम् अङ्गं न भवति, तर्हि सुपि च इति दीर्घः न भवेत्। अयमेकः दोषः। द्वितीयः दोषः देयं डुदायि दाने दाधातोः अचो यत् यत् प्रत्ययः दा य ईद्यति यति परे आकारस्य ईकारः दी य सार्वधातुकार्धातुकयोः इति गुणे देयम् इति रूपम्। इदानीं दी य आकारस्य एत्वं कृतम् ईद्यति यदि तस्य स्थानिवद्भावः तर्हि इक् नास्ति, तर्हि गुणः न भवेत्। अयं दोषः। तृतीयः दोषः लवनं लूयि धातोः करणे
ल्युट् प्रत्ययः सार्वधातुकार्धातुकयोः इति सूत्रेण गुणे लो अन यजोयवायावः अवादेशे लवनम् अत्र लो अन इत्यवस्थायाम् ओकारस्य स्वविधौ स्थानिवत्वे ऊकारः वर्तते ओकारः नास्ति अवादेशः न भवेत् एवं रीत्या स्वविधौ स्थानिवत्व स्वीकारे एते दोषाः आगच्छन्ति एते दोषाः परिह्रियन्ते कथं परिह्रियन्ते कुत्र दोषाः द्वाभ्यां देयं लवनं स्वविधौ स्थानिवत्वाङ्गीकारे दोषाः उक्ताः एते दोषाः वार्यन्ते नैष दोषः कथं वार्यते इत्युक्तौ स्वविधौ स्थानिवत्वं यदुक्तं तत् अनित्यम् इति ज्ञापनेन साधयति कथं द्वयोरेकस्य द्वयोः इति सौत्रः प्रयोगः देयं ऋणे देयम् इति प्रयोगः एवं लवनम् इति प्रयोगः प्रयोगत्रयं सौत्राः प्रयोगाः वर्तन्ते सौत्रप्रयोगदर्शनेन एतादृशस्थलेषु अथवा यत्र यत्र अनिष्टम् आपतति तद्दोषवारणाय किं ज्ञाप्यते स्वविधौ स्थानिवत्वम् अनित्यम् इति ज्ञाप्यते एवञ्च आदेशाश्रयाः ये भवन्ति ते सुपि च द्वाभ्यां देयं गुणः लवनम् अवादेशः एते प्रवर्तन्ते इति अन्यः अंशः पूर्वविधौ इति वर्तते पूर्वविधौ इत्यस्य स्थाने अपरविधाविति वक्तव्यम् इति किल उक्तं तस्य प्रयोजनं स्वविधौ स्थानिवत्व संपादनम् इत्युक्तम् अपरविधाविति कथन आवश्यकता नास्ति पूर्वविधौ इत्यनेनैव स्वविधौ स्थानिवद्भावोऽपि सिद्ध्यति कथं सिद्ध्यति इत्युक्तौ पूर्वस्य विधिः कस्मात् पूर्वस्य इत्युक्तौ अवध्याकांक्षायां निमित्तात् पूर्वस्य इत्युक्तौ स्वविधौ अपि स्थानिवत्वं तत्र सिद्ध्यति तर्हि मूर्धाभिषिक्तम् उदाहरणं वर्तते किमुक्तं मूर्धाभिषिक्तम् उदाहरणं पट्व्या मृद्व्या इति अचः परस्मिन् पूर्वविधौ इत्यस्य पटु ई आ तत्र पटु ई ईकारस्य प्रथमतः यनादेशः पट य आ निमित्तात् पूर्वस्य स्थानिवत्वेन पटु इत्यत्र उकारस्यापि यनादेशः सिद्ध्यति पट्व्या इति तत्र निमित्तात् पूर्वस्य इत्युक्तं यकारेण व्यवधानं वर्तते किल इत्युक्तौ पूर्वशब्दः व्यवहिते अव्यवहितेऽपि वर्तते इति मधुरायाः पूर्वः इत्युक्तौ मधुरायाः पूर्वः कश्चन देशः इत्युक्तौ मध्ये कश्चन किमपि भवेत् एवञ्च व्यवहितेऽपि अव्यवहितेऽपि पूर्वशब्दः लोकेऽपि दृश्यते इति
ततः उच्यते अथवा पुनरस्तु आदेश एव संबध्यते इति। आदेशात् पूर्वस्य पूर्वं किमुक्तं निमित्तात् पूर्वस्य इत्युक्तम्। इदानीम् उच्यते पूर्वविधौ परनिमित्तः अजादेशः स्थानिवत् स्यात् इति। पूर्वस्य विधौ कर्तव्ये। कस्मात् पूर्वस्य? आदेशात् पूर्वस्य। आदेश एव तत्र संबध्यते इति। यदि आदेशात् पूर्वस्य इत्युच्यते तर्हि कथं तत्र स्वविधौ स्थानिवद्भावः आयन् आसन् इत्यादीनि प्रयोजनानि वर्तन्ते किल, तानि कथं सिद्ध्यन्ति इति प्रश्नः आगतः। तस्य सिद्धान्ती समादधाति नैतानि सन्ति प्रयोजनानि, नाम एतानि अन्यथा सिद्धानि भवन्ति। अर्थात् आयन् आसन् विधिशब्दः कर्मसाधनः वर्तते, भावसाधनोऽपि वर्तते। पूर्वस्य विधिं प्रति स्थानिवद्भावः, भावसाधने पूर्वस्य स्थितिं प्रति स्थानिवद्भावः। आयन् आसन् पूर्वस्य विधिं प्रति स्थानिवत्वे आडागमः सिद्ध्यति। धिन्वन्ति कृण्वन्ति तत्रापि। दध्यत्र इत्यत्र संयोगान्तलोपः प्राप्नोति किल इत्युक्तौ यनः प्रतिषेधो वाच्यः। अपीपचन् तत्र वारणं तत्रापि परिहारः उक्तः। अतः एतेषां प्रयोजनानाम् अन्यथा सिद्धत्वेन नैतानि सन्ति प्रयोजनानि। स्वविधौ स्थानिवद्भावस्य यदि स्वविधौ स्थानिवत्वं न स्यात् तर्हि एतानि प्रयोजनानि इति वक्तुं न शक्यते इति सिद्धान्तिना उक्तम्। अस्य योगस्य मुख्यानि प्रयोजनानि उच्यन्ते। स्तोष्याम्यहं पादिकम् औदवाहिं ततः श्वोभूते। श्वोभूतिः नाम कश्चन शिष्यः। पादिकम् औदवाहिं शातनीं पातनीं धारणीं रावणीं स्रंस्यते ध्वंस्यते। स्तोष्यामि। एतानि अस्य योगस्य प्रयोजनानि अहं कथयामि। हे श्वोभूते, नेतारौ, हे शिष्यौ आगच्छतम्, अहं कथयामि। एतानि प्रयोजनानि पादिकम् औदवाहिम् इत्यादीनि इति प्रयोजनानि अस्य योगस्य कथयति। एतानि प्रयोजनानि विव्रियन्ते पादिकः इति। पादिकः पद्भ्यां चरति। ठक् प्रत्ययः। पाद ठस्य इकः पाद इक अल्लोपः। पादः पद पदादेशः प्राप्नोति, अनिष्टं रूपं स्यात्। अचः परस्मिन् इति अल्लोपस्य स्थानिवत्वेन अत्र पाच्छब्दान्तं यदङ्गं भं नास्ति, पदादेशस्य आपत्तिः नास्ति। औदवाहिः उदवाह उदकं वहति। उदकशब्दस्य उदादेशे उदवाह कर्मण्यन् उदवाहस्य अपत्यम् अत इञ् आदिवृद्धौ औदवाहि। अत्र वाहवूट् किं प्राप्नोति? औदवाह प्राप्तौ सत्याम् औदवाह इति किल। कथं वारणीयम्? अल्लोपस्य स्थानिवत्वात् तेन व्यवधानेन वाहवूट् इत्यस्य प्राप्तिः नास्ति। शातनी पातनी शातन पातन ल्युडन्तः। ततः ङीप् शातन पातन ई अल्लोपे शातनी पातनी। अत्र अल्लोपो नः प्राप्नोति। अल्लोपस्य स्थानिवत्वेन दोषः वार्यते।
धारणि रावणि धारणा रावण इञ् प्रत्ययः धारणि धारणस्य धारणि धारणा इ एवं स्थिते अतो लोपः यस्येति च अल्लोपः अल्लोपस्य धारन् इ इत्यवस्थायां नस्तद्धिते टिलोपः प्राप्नोति अल्लोपस्य स्थानिवत्वेन टिलोपापत्तिः नास्ति स्रंस्यते ध्वंस्यते स्रंस् धातोः निजन्तात् कर्मणि यक् स्रंस् नेः लोपः स्रंस्यते अत्र अनिदितां हल उपधायाह्नीति न लोपः प्राप्नोति निलोपस्य नेरनिटीति निलोपः कृतः किल निलोपस्य स्थानिवत्वेन तेन व्यवधानात् अत्र अनिदिताम् इति नलोपस्य आपत्तिः नास्ति एतानि अस्य योगस्य प्रयोजनानि।